उपमा कालिदासस्य कविता कामिनी कान्तः कालिदासः कस्य सचेतसः चेत न आवर्जयति तस्य काव्यसौन्दर्य प्रेक्षं प्रेक्षं स हृदयः सुधीः तस्य कलाकौशलं प्रशंसन्ति तस्य सूक्तस्य सुधासिक्तः मञ्जर्ये एव चेतोहरा सन्ति। कालिदासः सर्वान् अपि महाकवीन् औपमन्ये अतिशेते अतः साधुश्चेते उपमा कालिदासस्य उपमाया स्वरूपं का नाम उपमा कथं च एषा काव्यस्य उपकर्त्री विश्वनाथानुसारं वस्तुद्वयस्य वैधर्म्य विधाय साम्यमात्रं चेत उच्यते एकस्मिन् वाक्ये तर्हि सा उपमा एषा उपमा सौदामिनी इव विपुले वाङ्मये विद्योतते काव्य शरीरे महतीं मंजुलतां समादधाति उपमा प्रयोगे कालिदासस्य अपूर्वं वैशारद्यं विद्यते तस्य उपमासु न केवलं रम्यता यथार्थता पूर्णता विविधता च अपि तु सर्वत्र एव साम्यम औचित्यं च लिङ्गसाम्यस्य औचित्यस्य च समाश्रयेण तस्य उपमासु काचित् अपूर्वा चारुता सम्पद्यते तस्य काव्यादिषु शतशः उपमा प्रयोग स्थलानि सन्ति रघुवंशे तु उपमा प्रयोगः सर्वातिशायी दीपशिखा कालिदासः उपमा प्रयोगे चातुर्येण एव सः दीपशिखा कालिदास इति प्रसिद्धम् अवाप पतिंवरा इंदुवती दीपशिखा इव व्यराजत सा यं यं नरेन्द्रम् उज्झितवती स स विवेणुवदनो विशस्नः अभवत् रघुवंशे कथितं यत् संचारिणी दीपशिखेव रात्रौ यं यं व्यतीताय पतंवरा सा नरेन्द्रमार्गाट् इव परपेदे विवर्णभावं स स भूमिपालः उपमा कालिदासस्य कृतिषु अनेकेष उपमा प्रयोग स्थलानि विद्यन्ते कालिदासीयाः उपमाः चतुर्धा विभाजयितुं शक्यन्ते शास्त्रीयाः मूर्तस्य अमूर्तत्वेन साम्यं प्रकृतिसम्बद्धः विविधविषयसम्बद्धः अस्य वर्गीकरणस्य अनेके उपभेदाः वर्तन्ते शास्त्रीय उपमा इमा शास्त्रीयाः उपमा अपि वेद धर्म यज्ञ विद्या व्याकरण राजनीति ज्योतिष आदि विषय भेदेन अनेका विधाः सन्ति वेद विषय यथा आसीन मैक्षितामाद्यः प्रणव छन्दसामिव मनु तथा एव नृपाणाम् अग्रिमो अभूत् यथा मंत्राणाम् ओंकारः सुदक्षिणा नन्दिन्या मार्गं तथा एव अन्वगच्छत् यथा स्मृतिः श्रुते अर्थम तस्याः खुरन्यास पवित्रपांशु मपांसलानां धुरी कीर्तनीया मार्गम मनुष्येश्वर धर्मपत्नी श्रुतिरिवार्थम स्मृतिर्वर्गच्छत् दर्शन विषया यथा बुद्धे कारणम अव्यक्तम मूल प्रकृति वा तथा सरयू नद्या कारणम मानसम सरः ब्राह्म्यम सरः कारणम माप्त वाचो बुद्धेरिवा व्यक्त मुदारयन्ति दिलीपस्य कृति विशेषा प्राक्तना संस्काराः इव फलानुमेया आसन् फलानुमेयाः प्रारब्धा संस्काराः प्राक्तना इव गंभीराया नद्याः पयो निर्मलं मानसम इव वर्तते मेघश्च तत्र छायात्वेन प्रतिबिंबितो भविता गंभीराया पयसि सरितश्चेतसीव प्रसन्ने छायात्मापि प्रकृति शुभगो लप्स्यते ते प्रवेशम यज्ञ विषय का नृपो
दुष्यन्तः शकुन्तला अपत्यं भरतः च एतत् त्रयं कर्मशः विधिः श्रद्धा वित्तं च इति त्रयाणां समन्वयो वर्तते। दिष्ट्या शकुन्तला साध्वी सदपत्यमिदं भवान् श्रद्धा वित्तं विधिश्चेति तृतीयं तत्समागतं। शकुन्तला अनुरूपं भर्तारं तथा एव प्राप्ता यथा धूमाकुल लोचनस्य यजमानस्य वयनौ एव आहुति। विद्याविषयः विद्या यथाभ्यासेन चकास्ति तथा नंदिनी सेव्या प्रसादनीयाः। व्याकरणविषया अपवादनियमो यथा उत्सर्गं वाद्यं तथैव शत्रुघ्नो लवणासुर बभासे। राजनीति विषयः प्रभाव शक्ति मंत्र शक्ति उत्साह शक्तिश्च इति त्रयं यथा अक्षयम अर्थम सूते तथा सुदक्षिणा पुत्रम भृगुम असूत। असूत पुत्रम समये समिसमा त्रिसाधना शक्ति रिवार्थ मक्ष्यम। ज्योतिष विषय का उपरागान्ते शशिना समुद्गता रोहिणी योग्यम मूर्त रूपम अमूर्तत्वेन साम्यम। कालिदासः प्रायशो मूर्तत्वेन साम्यम प्रदर्शयति। क्वचित् च मूर्तस्य अमूर्तत्वेन सजीवस्य निर्जीवेन भावपदार्थस्य अभावपदार्थेन उपमं में प्रतिपादयति। यथा दिलीपः क्षात्र धर्मवत् बभौ आत्मकर्म क्षमं देहं क्षात्रो धर्म इवाश्रितः। स नंदिन्या धवलं क्षीरं यशसा उपमा इति शुभ्रं यशो मूर्तमेवातितृष्णः। क्वचित् निर्जीवस्य अपि सजीवेन स उपम्ये लक्ष्यते। क्षिप्रावातं चाटुकारो जन इव स्त्रीणां खेदं हरति। यत्र स्त्रीणां हरति श्रुतग्लानि मंगानुकूलः क्षिप्रावात प्रियतम इव प्रार्थना चाटुकार। मेघदूते पूर्वमेघे कथितम्। स पार्वती परमेश्वरौ वागर्थाविव स्थितौ वागर्थाविव संपृक्तौ वागर्थ प्रतिपत्तये जगतः पितरौ वंदे पार्वती परमेश्वरौ। प्रकृति संबद्ध कामदेव विनाश निविशष्णा रथिः वायुवेगारिथ दीपस्य धूमावृत वर्तिका इव विषाद निमग्ना संजातः शोकाकुलस्य जन्म से अतीव मनोहरम मनोवैज्ञानिकं विश्लेषणम् इदम्। एका अन्या हृद्या कल्पना मूला उपमा प्रस्तूयते। यत्र राज्ञो दिलीपस्य राज्ञासु दक्षिणायाः च अंतरे वर्तमाना कामधेनुसुता नंदिनी तथा एव अशोभत। यथा दिवसरात्रौ मध्ये संध्याः यथा संध्यायाः महत्त्वं तथा एव नंदिन्याः महत्त्वम् अत्र अभिव्यञ्जते। पुरस्कृता वर्तमनि पार्थिवेन प्रत्युत्गता पार्थव धर्मपत्न्या तदंतरे सा वीरराजधेनुर्दिनक्षपा मध्यगतेव संध्या। रघुवंश तथा शाकुंतले अपि कथितं यत् शकुंतलायाः कमनीय कलेवरं लता अनुचकार। कवि कल्पना अत्र रम्या। अधरः किश्लय रागः कोमल विटमानुकारिणौ बाहु कुसुमम् इव लोभनीयं यौवन मंगेषु सन्नद्धम्। कण्वस्य आशीर्वादो यत् शकुंतला सूर्यमिव तेजस्विनं सुतं प्रसूयेत। तनियं चिरात् प्राचीवार्कं प्रसूय च पावनम्। कण्वमुनिं प्राप्ता शकुंतला अर्क वृक्षोपरि पतितं कुसुमम् इव अस्ति। शाकुंतले राजा दुष्यन्तः शकुंतलां पुष्पम् इव रत्नम् इव मधुवत् च गणयति। अनाघ्रातं पुष्पं किश्लयमूलं कररुहि रनाविद्धं रत्नं मधु नवमनास्वादितरसं। विविध विषय संबद्धता सिंह प्रभावात् ईशु प्रयोगे विफलीकृतो दिलीपः शिवशक्त्या निश्चलीकृतः इंद्र इव रराज
इंद्रधनु संपर्केण मेघस्य सा एव शोभा भविता या मयूरपक्षेण गोपीवेशस्य विष्णोः मेघदूते। कालिदासः कवि यशो लाभार्थिनम् आत्मानम् उद्बाहुं वामनम् इव मनुते रघुवंशे। कैलास अलका नगरी प्रासाद संगता मेघाव्रता च तथा एव अति तरां रोचते यथा मुक्ता ग्रंथिम अलकम दधाना काचित् कामिनी या वह काले वहति सलिलोद्गार मुच्चैर्विमाना मुक्ता जाल ग्रंथित मलकम कामिनी वाभ्र वृंदम। अनेन विवेचेन ज्ञायते यत् वस्तुतः उपमाया क्षेत्रः कालिदासे सार्वभौमः सम्राट् वर्तते।